तनुत्विषां बलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। रसगंगाधरस्य प्रथमानने उत्तमोत्तम काव्य प्रकरणे अप्पय दीक्षितेन निःशेषच्युत इत्यादि पद्यस्य तथा व्याख्यानं कृतं, येन व्यंजकानां चन्दनच्यवनादीनाम् असाधारण्यं सिद्ध्यति। चन्दनच्यवनादीनां सम्बन्धः स्नानेनैव सम्भवति। चन्दनच्यवनादीनां सम्बन्धः संभोगेनैव सम्भवति इति अप्पय दीक्षितेन प्रतिपादितम्। इत्थं व्यंजक चन्दनच्यवनादीनां असाधारण्यं प्रतिपादितम्। व्यंजकानाम् असाधारण्यं दोषः अस्ति। यस्मिन् पदार्थे असाधारण्यं भवति, यस्य पदार्थस्य केनचित् एकेनैव पदार्थेन जन्यता भवति, स पदार्थः वस्तुतः लिंगं भवति। तत्र लिंगत्वं भवति, व्यंजकत्वं न भवति। तो व्यंजकाः अर्थाः साधारणाः एव भवन्ति, न तु असाधारणाः। असाधारण्यं व्यंजनायाः प्रतिकूलं भवति, साधारण्यं तु व्यंजनायाः अनुकूलम् अस्ति। अत्र काव्यप्रकाशस्य वचनानि प्रमाणरूपेण प्रतिपादितानि। काव्यप्रकाशकारोऽपि स्तनतटयोः चन्दनच्यवनं स्नानेनापि स्वीकरोति, संभोगेनापि स्वीकरोति। चन्दनच्यवनादौ स्नानजन्यतापि वर्तते, एवं च संभोगजन्यतापि अस्ति। असाधारण्यं व्यंजकानां दोषाय कल्पते। अयमेव विषयः गतदिनेपि विचारितः। रसगंगाधरे एतद् विषय संबद्धः यः ग्रन्थः वर्तते, अग्रिमः स एवम् अस्ति। अपि चात्र तदन्तिकमेव रन्तुं गतासीति व्यङ्ग्यशरीरे तदन्तिकगमनं रमणरूपफलांशश्च इति द्वयं घटकम्। अस्य अभिप्रायः अस्ति
निशेषच्युत चंदनम इति श्लोकः काव्य प्रकाशे ध्वनेः उदाहरण रूपेण प्रस्तुतः। तत्र उक्तं यत् व्यङ्ग्यार्थः अत्र कः वर्तते तर्हि जिज्ञासायां प्रतिपादितं कि तदन्तिकमेव रन्तुं गतासि। विरहिणी नायिका दूतिं वस्तुतः वापीं स्नातुं न गता अपितु रन्तुं संभोग क्रियां कर्तुं तस्य मम नायकस्य अन्तिकम् एव समीपम् एव त्वं गता। व्यङ्ग्यार्थः अस्ति तदन्तिक गमनम् अथवा एवं वक्तव्यं तदन्तिक गमन प्रयोज्यं विशिष्टं रमणम् कि त्वं तो रमण प्रयोजनकं तदन्तिक गमनम् इति व्यङ्ग्यस्य शरीरं वर्तते, स्वरूपं वर्तते। अस्य व्यङ्ग्यशरीरस्य द्वौ घटकौ स्तः, द्वौ अवयवौ स्तः, द्वाभ्याम् अवयवाभ्याम्। अत्र व्यङ्ग्यस्य शरीरं स्वरूपं घटितं वर्तते। तदन्तिक गमनं वर्तते कारणम्। तदन्तिक गमनजन्यं रमणम् अत्र व्यङ्ग्यशरीरम् अस्ति। एवं व्यङ्ग्यशरीरस्य घटकद्वयम् अवयवद्वयम् अत्र अस्ति। तदन्तिक गमनं रमणरूपं फलं च। अस्य द्वौ अंशौ स्तः। तदेव अत्र प्रतिपादितं कि अपि च अत्र निशेषच्युतचन्दनम् इति पद्ये तदन्तिकमेव रन्तुं गतासि तस्य समीपमेव रमणाय गतासि इति व्यङ्ग्यशरीरे व्यङ्ग्यस्वरूपे तदन्तिकगमनं रमणरूपफलांशश्च इति द्वयम् यः अंशः वर्तते स अप्पय दीक्षितस्य व्याख्यानेन न संभवति। तदन्तिक गमन रूपे स्वीक्रियते। काव्य प्रकाशकृता तदन्तिकमेव रन्तुं गतासि इति व्यङ्ग्यम् उक्तम्। तत्र तदन्तिक गमन रूपांशः यः वर्तते तत्र व्यङ्ग्यता
अप्पय दीक्षित व्याख्यान अप्पय दीक्षित रीत्या चंदन च्यवनादीनां संभोगे नैव संबद्धतया असाधारण्यम स्वीक्रियते। तदेव उच्यते तत्र तत्र तदंतिकमेव रंतुं गतासि इति व्यंग्य शरीरे। तत्र पदेन तत्पदेन अत्र पूर्वोक्तम व्यंग्य शरीरम परामृश्यते। तत्र तदंतिकं गतासि तस्य समीपं त्वं गता इति यः अंशः वर्तते तस्य अंशस्य त्वन्मते तव अप्पय दीक्षितस्य मते व्यंग्यत्वं यत् वर्तते तत् व्यंग्यत्वं दुरुपपादं वर्तते, असाध्यं वर्तते, दुःखेन उपपादयितुं योग्यं वर्तते। अर्थात तत्र व्यंग्यत्वं साधयितुं न शक्यते। कथं चंदनच्यवनादीनां अर्थानां संबंधः संभोगे नैव संभवति, संभोगजन्यता एव अस्ति। स्नानेन सह संबंधः नास्ति। त्वदुक्ते व्याख्याने तटादि घट्टानां चंदनच्युति प्रभृतीनां अर्थानां स्नानेन सह संबंधः नास्ति। अतः मुख्यार्थबाधः जातः। शब्देन लक्षणया तत्र गमन विधिरूपः अर्थः बोध्यः भवति। तर्हि तदन्तित गमन विधिरूपः यः अर्थः वर्तते स लक्षणा विद्यः भवति। अतः तदंतिक गमन रूपस्य अंशस्य व्यंजना विद्यत्वं व्यंजना विषयत्वं न संभवति। काव्य प्रकाश कृता तु तत्रापि व्यंग्यत्वं स्वीकृतम्, किन्तु त्वद्व्याख्यानानुसारेण तादृशानां चंदनच्यवनादीनां स्नानेन संबंधः न संभवति, संभोगेनैव संबंधः वर्तते। अतः तदंतिकं न गतासि इत्यनेन न इत्यनेन विधिरूपार्थः प्रतीयते। तदंतिकम् एव त्वं गतासि। तदेव अनया पंक्त्या प्रतिपाद्यते। त्वदुक्तरीत्या त्वया अप्पय दीक्षितेन उक्ता या वर्तते रीतिः, व्याख्यान रीतिः या वर्तते चंदनच्यवनादीनाम् असाधारण्यम् यत् प्रतिपादितं वर्तते तदुक्तरीत्या विशेषण वाक्यार्थानां
निःशेषेति प्रतिपाद्यानां, ये तत्र विशेषण वाक्यार्थाः सन्ति। मुख्यः वाक्यार्थः तत्र वर्तते तस्याधमस्य अन्तिकं न गतासि। अस्य मुख्य वाक्यार्थस्य विशेषण रूपेण अंग रूपेण चन्दनच्यवनादयः अर्थाः सन्ति। अतः निःशेषेति प्रतिपाद्यानां निःशेषच्युत चन्दनम् इत्यादि वाक्येन इत्यादिभिः वाक्यैः प्रतिपादितानां विशेषण वाक्यार्थानां स्तनतटादि घटित चन्दनच्यवनादीनां वाच्यार्थे वापि स्नाने, वाच्यार्थः तत्र वर्तते वापि स्नानम कि वापिम स्नातुमितो गतासि। तो वाच्यार्थः जब वर्तते वापि स्नानम तत्र बाधितत्वात् वापि स्नानेन सह चन्दनच्यवनादीनां वाक्यार्थानां संबंधः न भवति। चन्दनच्यवनादयः तत्र वाच्यदशायां वापि स्नानस्य साधनाय एतेषां चन्दनच्यवनादीनाम् अर्थानां प्रतिपादनम् अस्ति। स्तनतटादि घटित चन्दनच्यवनादि पदार्थेषु वापि स्नानजन्यत्वम् अस्ति इति वाच्यदशायां बोध्यते। किन्तु भवतः अप्पयदीक्षितस्य व्याख्यानेन अयं वाच्यार्थः बाधितः। यतो हि स्तनतटादि घटित चन्दनच्यवनादयः स्नानेन साध्याः न सन्ति, संभोगे नैव साध्याः सन्ति इति भवता प्रतिपादितम्। तर्हि त्वदुक्तरीत्या निःशेषेति प्रतिपाद्यानां विशेषणवाक्यार्थानां वाच्यार्थे वापि स्नाने बाधितत्वात् एवं मुख्यार्थ बाधः जाता। अतः किं भवति, यथा उच्यते वाच्यदशायां क्वचित् त्वं तत्र न गता, यथा अत्रैव कि तस्याधमस्य अन्तिकं त्वं न गता। अतः न शब्दस्य यः मुख्यार्थः निषेधः स निषेधरूपः अर्थः अत्र न संभवति। यतो हि चन्दनच्यवनादयः पदार्थाः स्नानेन सम्बद्धाः न सन्ति। भवदुक्तरीत्या संभोगे नैव सम्बद्धाः सन्ति। संभोगः तदन्तिक गमनं विना न संभवति। अतः न शब्दः अत्र विपरीत लक्षणया विरोधी लक्षणया विधि रूपम अर्थम प्रतिपादयति। एवं अत्र निषेध रूपेण वाच्यार्थेन
गमन विधि रूपः अर्थः लक्ष्यः भवति भवतः मते। क्वचित् तु विधि रूपः अर्थः भवति किंतु बाधितः यदा स विधि रूपः वाच्यार्थः भवति तदा निषेध रूपः वाच्यार्थः निषेध रूपः अर्थः लक्ष्य भवति। तो न गता इति न शब्देन अत्र लक्ष्यार्थः एव तदन्तिक गमनं स्यात्। और क्वचित् तु गता इति यदि उच्यते तो प्रकरणवशात् न गता इति लक्ष्यार्थः भवति। तथा एवं विरोधी लक्षणा यत्र विरोधी यत्र मुख्यार्थ लक्ष्यार्थयोः वैपरीत्य संबंधः भवति तत्र विरोधी लक्षणा भवति। यथा अन्यत्रापि वर्तते कि यस्य कस्यचित् पुरुषस्य मुखं दृष्ट्वा कश्चित् गच्छति तर्हि तस्य कल्याणं न भवति। अभद्रमुखः सः वर्तते किंतु यदि तत्र प्रयुज्यते भद्रमुखः अयम् अत्र भद्र शब्दः विपरीत लक्षणया अभद्र रूपस्य अर्थस्य शेति प्रतिपाद्यानां वाच्यार्थे वापि स्नाने बाधितत्वात् वाच्य कक्षागत प्रधान वाक्यार्थी भूत विधि निषेध प्रतिपादकाभ्याम वाच्य कक्षाम गतौ अर्थात वाच्य दशायां विद्यमानौ प्रधान वाक्यार्थी भूतौ यौ विधि निषेधो भवतः तयोः प्रतिपादकाभ्यां बोधकाभ्यां गता इति न गता इति शब्दाभ्यां क्रमेण विरोधी लक्षणया निषेधस्य विधेश्च प्रतीतेः उपपत्तेः सिद्धेः यत्र वाच्यदशायां विधिवाचकः गमन विधिवाचकः गता इति पदं स्यात् सोऽर्थः यदि बाधितः भवति तदा विरोधी लक्षणया बोध्यते लक्ष्यार्थः भवति न गता गमन निषेधः लक्षणया बुध्यते। यदि क्वचित् न गता इति शब्दः अस्ति तर्हि गमन निषेध रूपः अर्थः अत्र वाच्यः वर्तते किंतु प्रकरणवशात् यदि स बाधितः भवति तदा तु गमन विधि रूपः अर्थः लक्षणया उपस्थाप्यते बोध्यते। एवं अत्र विशेषण वाक्यार्थानां वापि स्नानेन सह अन्वयः संबंधः न भवति भवदुक्तरीत्या संभोगेनैव संभवति। संभोगः तदंतिक गमनं विना न संभवति अतः तदंतिक गमन विधि रूपः अर्थः यत्र लक्ष्यः भवति लक्षणा विद्यः भवति। यह लक्ष्यार्थः भवति
लक्षणा तदैव प्रवर्तते यदा मुख्यार्थबाधः त्वदुक्त व्याख्याने विशेषण वाक्यार्थानां वापि स्नानेन सह संबंधः न संभवति संभोगे नैव संभवति वाच्यार्थः वर्तते तदन्तिक गमनम् नास्ति अतः मुख्यार्थबाधेन लक्षणायात। तो लक्षणया बुद्ध्या जः अर्थः भवति स व्यङ्ग्यः न भवति। यथा गंगायां घोषः इत्यत्र गंगा शब्दस्य मुख्यार्थे प्रवाह विशेषे घोषाधिकरणत्वस्य बाधा भवति तदा लक्षणया तटरूपः अर्थः बोध्यते। तटरूपः अर्थः तत्र लक्ष्यः वर्तते। लक्षणा विषयः अर्थः व्यक्तिवेद्यः न भवति। इदमेव अनेन वाक्येन रसगंगाधर कृता प्रतिपाद्यते। नहि मुख्यार्थबाधेन उन्मीलिते अर्थे व्यक्ति वेद्यता उचिता। मुख्यार्थबाधेन अर्थात मुख्यार्थबाधे सति लक्षणया योऽर्थः उपस्थापितः भवति। तस्मिन् अर्थे व्यक्ति वेद्यता व्यक्त्या व्यंजनया वेद्यता न भवति। व्यंजना जन्य ज्ञान विषयता न भवति। लक्ष्य अर्थ व्यंग्य न भवति। इत्थम अप्पय दीक्षित व्याख्यान पक्षे तदंतिक गमन रूपः जः व्यंग्यार्थस्य अंशः वर्तते तत्र लक्ष्यता संभवति न तु व्यंग्यता। तस्मिन्नपि अंशे व्यंग्यता एव काव्य प्रकाशकारस्य अभिमता वर्तते। तो नहि मुख्यार्थवादेन उन्मीलिते अर्थे व्यक्ति वेद्यता उचिता अस्ति। पुनः उदाहरणं दीयते यथा अहो पूर्णं सरो यत्र लुठन्तः स्नान्ति मानवाः। कश्चित् वदति अहो आश्चर्यं वर्तते पूर्णं सरः पूर्णः अस्ति जलेन परिपूर्णः अस्ति यत्र मानवाः लुठन्तः स्नान्ति लुण्ठनं कुर्वन्तः स्नानं कुर्वन्ति। अत्र लुठन्तः इति मानवाः इत्यस्य विशेषणम्। स्नान्ति इति क्रिया वर्तते। तो स्नान क्रियायाः कर्तारः ये अत्र सन्ति मानवाः तत्र लुण्ठन क्रिया विशेषणम् लुण्ठन क्रिया कर्तृत्वं वर्तते। तो लुठन्तः इति लुण्ठन क्रिया या वर्तते मानवाः इति कर्तृविशेषणम् तस्य अनुपपत्तिः भवति कि यदि तत्र
पूर्णं सरः भवेत् तर्हि लुण्ठनं मानवैः कथं कर्तुं शक्यते। यदि सरः पूर्णं न भवति इति पदं वर्तते, स विपरीत लक्षणया अपूर्ण रूपम अर्थम बोधयति। कि तडागः सरः अपूर्णम् अस्ति, अतएव मानवाः तत्र स्नान्ति, कथं तो लुठन्तः स्नान्ति। तो यथा यत्र पूर्ण शब्दे लक्षणा समुल्लसति, पूर्ण रूपार्थस्य लोठन क्रियया लुण्ठन क्रियया संबंधाभावात् अत्र विरोधी लक्षणया पूर्णत्वाभाव रूपः अर्थः बोध्यते। तो पूर्णत्वाभाव रूपे अर्थे अत्र व्यक्ति वेद्यता नास्ति, लक्ष्यता एव वर्तते, लक्षणा वेद्यता एव वर्तते। इत्यत्र कर्तृविशेषणं लुठन्तः इति यत् कर्तृविशेषणं वर्तते, मानव रूप कर्तृविशेषणं यत् लुण्ठतः इति पदेन बोध्यं लुण्ठनं वर्तते, तस्य सरसः पूर्णत्वे अनुपपत्तेः। यदि सरः पूर्णम् अस्ति, सरसि पूर्णता स्यात्, तर्हि स्नानकर्तृषु मानवेषु वर्तते, तस्याः अधीनः वर्तते उल्लासः, यस्य बोधः यस्य उल्लासः बोधः यस्य तस्मिन् पूर्णत्वाभावे व्यक्ति वेद्यता यथा नास्ति, तथैव तदन्तिक गमन रूपे अर्थे व्यक्ति वेद्यता न संभवति। कर्तृविशेषणस्य अनुपपत्तेः अधीनः वर्तते, अर्थात कर्तृविशेषणस्य या अनुपपत्तिः बाधः तेन उल्लसितः लक्षणया बोधितः यः भवति, अपूर्णता रूपः अर्थः पूर्णत्वाभाव रूपः अर्थः तस्मिन् पूर्णत्वाभाव रूपे अर्थे व्यक्ति वेद्यता नास्ति। तर्हि मम्मट मत विरोधः स्पष्टः एव वर्तते। वाग्देवतावतारः मम्मटः तदन्तिकमेव रन्तुं गतासि इति प्रधानेन प्राधान्य तदन्तिक गमन जन्यं रमणम् अत्र व्यङ्ग्यम् अस्ति इति मम्मटस्य अभिप्रायः। तत्र तदन्तिक गमन रूपः यः अंशः स त्वदुक्त व्याख्यान रीत्या व्यङ्ग्यः न संभवति, स तु लक्ष्यः भवति। लक्ष्यः यः अर्थः वर्तते स व्यक्ति वेद्यः न भवति, व्यञ्जना बुद्ध्या न भवति, व्यङ्ग्यः न भवति। इत्थं स्तनतटादि घटित चंदन च्यवनादीनां वाक्यार्थानां संभोगे नैव संबद्धतया असाधारण्यं यदा स्वीक्रियते, तर्हि तदन्तिक गमन रूपस्य व्यङ्ग्य शरीरस्य लक्ष्यता स्तनतटादि घटितानां चंदन च्यवनादीनां
तंभोगेन सह असाधारण्यम अस्ति, व्याप्ति ही अस्ति, अविनाभावः अस्ति इति न वक्तुं शक्यते। अविनाभावः स्वीक्रियते तर्हि अनुमेयः एव अर्थः भवति इति पूर्वं प्रतिपादितं, किन्तु अत्र प्रतिपाद्यते यत् लक्षणावेद्यता स्यात्, तदन्तिगमनस्य लक्ष्यत्वं भवेत्। अत्र अप्पय दीक्षित पक्षतः कश्चन विवक्षति, वक्तुम् इच्छति यत् तदन्तिक गमन रूपः अर्थः लक्ष्यः एव भवतु, किन्तु रमण रूप विशिष्टस्य व्यंग्यता यदि न भवति मन्मते तर्हि विशिष्टस्य व्यंग्यता न भवति, अपितु रमण रूपस्यैव अर्थस्य व्यंग्यता भवतु। रमण रूपः अर्थः अत्र सा द्विधा अस्ति, शाब्दी व्यंजना, आर्थी व्यंजना च। शाब्दी व्यंजना अपि द्विधा भवति, अभिधा मूल व्यंजना, लक्षणा मूल व्यंजना। यत्र वाच्यार्थस्य व्यंजकत्वं भवति तत्र शब्दस्य व्यंजकत्वं भवति, तत्र शाब्दी व्यंजना स्वीक्रियते। परिवृत्य सहिष्णवः यत्र शब्दाः भवन्ति व्यंजकाः, तत्र शाब्दी व्यंजना मन्यते। तो अभिधा मूल व्यंजना अस्ति, सा नानार्थ स्थले स्वीकृता अस्ति। लक्षणा मूल व्यंजना या वर्तते, सा लक्षणा स्थले यथा गंगायां घोषः, अत्र लक्षणया तटरूपः अर्थः वर्तते। तो लक्षणया तटरूपः अर्थः बोध्यते, तो लक्ष्यः अस्ति तटरूपः अर्थः। तो तटरूपः जः लक्ष्यः अर्थः यत्र वर्तते स एव अर्थः शैत्यपावनत्व। तो लक्ष्यार्थस्य अत्र व्यंजकत्वं भवति। काव्य प्रकाशकारे न उक्तम अपि पूर्वं सर्वेषां प्रायसोऽर्थानां व्यंजकत्वम् अपिष्यते, तत्र लक्ष्यस्य व्यंजकता भवति, वाच्यस्य व्यंजकता भवति। अत्र लक्षणामूलया व्यंजनया यथा गंगायां घोषः इत्यत्र शैत्यपावनत्वादीनां प्रतीतिः भवति, तो शैत्यपावनत्वादयः व्यङ्ग्याः भवन्ति, तटः लक्ष्यः भवति। तथैव अत्र तदन्तिक गमनरूपः अर्थः लक्ष्यः भवतु, तेन लक्ष्येन अर्थेन व्यञ्जनया रमण रूपः अर्थः व्यज्यते। अतः रमण रूपस्यैव अर्थस्य व्यङ्ग्यता स्वीकरणीया। इति अप्पय दीक्षित पक्षतः वक्तुं शक्यते। तदेव अत्र उच्यते, अथ यदि तदन्तिगमनस्य तस्य नायकस्य अन्तिके समीपे द्वितीयाः यत् गमनं वर्तते तस्य गमनस्य लक्षणा वेद्यत्वेपि लक्षणया बोध्यत्वेपि
रमणस्य फलांशस्य, रमणं यत् वर्तते फलांशः, लक्षणायाः प्रयोजनरूपः अंशः वर्तते। तब फलांशस्य रमणस्य अथवा गमनस्य फलं यत् वर्तते रमणं तस्य फलांशस्य लक्ष्य शक्ति मूलधनन ध्वनन व्यज्यत्वं, लक्ष्य शक्ति मूलं यत् वर्तते ध्वननम, लक्ष्यः यः अर्थः वर्तते तत्र या शक्ति अस्ति सामर्थ्यम, तो लक्ष्यार्थस्य सामर्थ्यम वर्तते मूलम, कारणम यस्य एतादृशं यत् वर्तते ध्वननम, ध्वनन शब्दः अत्र व्यञ्जना व्यापार परः अस्ति, व्यञ्जना अर्थः वर्तते ध्वनन शब्दस्य। तो लक्ष्यस्य या शक्तिः सामर्थ्यं सा एव मूलं वर्तते यस्य एतादृशं यदस्ति ध्वननं व्यञ्जनं व्यञ्जना तेन ध्वननेन वेद्यत्वं बोध्यत्वं रमण रूपस्य फलांशस्य अस्ति। तल्लक्षणामूल व्यञ्जना जन्य बोध विषयत्वं रमण रूपे फलांशे अस्ति, अतः ध्वनित्वं भवति। रमणांशः एव व्यङ्ग्यत्वेन स्वीक्रियताम्, लक्षणा मूलोऽत्र ध्वनिः स्वीक्रियताम्। तो रमण रूपस्य अर्थस्य व्यङ्ग्यत्वेन ध्वनेः उदाहरणता अस्य पद्यस्य संभवति। तकथयत् तो लक्ष्य शक्ति मूल ध्वनन वेद्यत्वम् अव्याहतम् एव वर्तते, व्याहतं नास्ति, अव्याहतं वर्तते, अर्थात सिद्धम् एव तत्र वर्तते। लक्ष्य एतावत् यावत् पूर्व पक्ष वर्तते, अथ इति आरभ्य इति चेत् इति पर्यन्तं पूर्व पक्षः अस्ति। पुनः उत्तर पक्षः उच्यते यत् भवतः अप्पय दीक्षितस्य मते रमणम् अपि व्यञ्जनावृत्ति वेद्यं न भवितुम् अर्हति, मने व्यङ्ग्यं न भवितुम् अर्हति। कथम्? तर्हि चित्रमीमांसायाम् अग्रे व्याख्याने अप्पय दीक्षितेन यदुक्तं तत् पंडितान् यत् नायिका दूतिं प्रति स्वकीयं नायकम् अधमं कथयति कि तस्य अधमस्य तस्य नायकस्य पूर्वम् अनुभूतः यः वर्तते, नाना कष्टानि यः ददाति, पुनः पुनः मां पीडयति, तस्य अधमस्य नायकस्य समीपं त्वं न गता। तो ईसा या नायिका वर्तते सा उत्तम नायिका अस्ति। सा स्वकीयं नायकं स्वकीयं पतिम् अधमं वदति कि अधमः अस्ति सा। अप्पय दीक्षितेन उच्यते कि या उत्तम नायिका भवति सा स्वकीयं पतिम् अधमं कदा वक्तुं शक्नोति? अधमत्वं कथं तत्र वर्तते? तो अधमत्वं द्विधा भवति।
जात्या अधमत्वं भवति। नायिका यदि भवेत् उच्चवर्णा अवरवर्णा च अवरवर्णश्च नायकः भवेत्। जन्मना अपकृष्टः भवेत् तदा नायिका अधमं वक्तुं शक्नोति। किन्तु सा नायिका पतिरूपेण यदा तं नायकं स्वीकृतवान्, अतः पतिरूपेण स्वीकारात् परं कदाचिदपि जात्या अपकर्षं नः इति जात्या अपकर्षं न वदति। पुनः अपकर्षः अधमत्वं संभवति कर्मणा, कि यदि कश्चित् तादृशं कर्म करोति येन स अधमा भवति। उच्चकुल प्रसूतोऽपि यदि चौर्यादिकं करोति व्यभिचारादिकं करोति तर्हि सोऽपि अधमः इति वक्तुं शक्यते। कर्मणापि अधमत्वं भवति। एषा नायिका यं स्वकीयं नायकम् अधमं वदति, स नायकः कर्मणा अधमः वर्तते। कर्म किमपि कृतवान् भवेत् तादृशं येन सा खिन्ना तम् अधमम् इति वदति। अत्र नायकस्य कर्म अपि द्विधा भवितुम् अर्हति, प्राचीनं पुरातनं नवीनं च। तर्हि नायके अधमत्वस्य कारणं किं पुरातनं कर्म वर्तते, प्राचीनं कर्म वर्तते, अथवा सद्यः नवीनं कर्म वर्तते। तर्हि अप्पय्य दीक्षितेन उक्तं यत् प्राचीनं कर्म अत्र अधमतायाः कारणं नास्ति, यतोहि नायिका स्वनायकस्य यत् प्राचीनं किमपि दुष्कर्म वर्तते व्यभिचारादि, तत्तु सोढवती, तस्य कर्मणः क्षमा अनया कृता, अतएव तु दूतिं प्रेषयति। तो दूतिं नायकम् अनुनेतुं सा प्रेषितवती। एतेन प्रतीयते यत् तस्मिन् नायके प्राचीन दुष्कर्म प्रयोज्यम् अधमत्वं नास्ति। तर्हि नवीनम् एव किमपि कर्म भवेत् तत्कर्म तु दूती संभोगः। तो दूती संभोग कारणादेव तस्मिन् नायके अधमत्वं संभवति। अत्र संभोग रूपम् अर्थं विना अधम शब्दस्य अधमत्व रूपः यः वाच्यार्थः वर्तते स नायके न संभवति। तर्हि यथा केनचित् उच्यते पीनो देवदत्तो दिवा न भुङ्क्ते, तो दिवाधिकरणक भोजनाभाव विशिष्टे पीनत्वं यदि शब्देन प्रत्यक्षतः वा यदि ज्ञायते, तर्हि तादृश भोजनाभाव विशिष्टे देवदत्ते पीनत्वस्य संबंधः अनुपन्नः। अतः तस्य पीनत्वस्य साधकं रात्रि भोजनं कल्प्यते, रात्रौ भुङ्क्ते इति। तो यथा पीनो देवदत्तो दिवा न भुङ्क्ते इत्यत्र पीनपदबोध्येन पीनत्वेन अर्थापत्ति प्रमाणेन रात्रि भोजनं बोध्यते,
तत्रात्रि भोजनम अर्थापत्ति प्रमाणेन वेद्यम अस्ति। तथैव अत्र नायके अधमत्वं नवीन दूती संभोग रूपेण दुष्कर्मणा बिना न संभवति। अतः अधम पदस्य वाच्यार्थः ज वर्तते अधमत्वं तत् अनुपपद्यमानम् असंगच्छमानम् अधमत्वम् अर्थापत्ति प्रमाणेन अर्थापत्या दूती संभोगं बोधयति। तो दूती संभोगः संभोगस्य अत्र नायके अधमत्वस्य दूती संभोगं विना अनुपपत्त्या दूती संभोगः अर्थापत्ति प्रमाण वेद्यः। अन्यथा अधमत्वान्यथा नुपपत्ति प्रसूतया अर्थापत्या अत्र संभोगस्य ज्ञानं भवति। तर्हि दूती संभोग अत्र अर्थापत्ति प्रमाणेन बोध्यः भवति, न तु शब्द प्रमाणेन बोध्यः। तत्र सिद्धान्तः वर्तते शब्दस्य अर्थः अर्थात शब्द प्रमाणेन बोध्यः स एव अर्थः भवति, यः अन्येन अर्थापत्यादि प्रमाणेन बोध्यः न भवति। अनन्यलभ्यः हि शब्दार्थः, शब्दस्य अर्थः अनन्यलभ्यः भवति। अन्यलभ्यः यः भवति तो अन्येन प्रमाणेन ज्ञातः यः ज्ञेयः यः अर्थः भवति स शब्दार्थः शब्द प्रमाणस्य विषयः न भवति इति सिद्धान्तः वर्तते। प्रमाणं हि अनधिगतार्थगन्त्री प्रमाणम् इति अज्ञातस्य अर्थस्य ज्ञापकं प्रमाणं भवति इति मीमांसामतं वर्तते। तो यदि कश्चन अर्थः अन्येनैव प्रमाणेन बोध्यः तर्हि शब्दस्य तत्र प्रमाणता न भवति, यतोहि शब्दः ज्ञातमेव अर्थं तत्र बोधयेत्। अतः अत्र रमण रूपस्यापि अंशस्य संभोग रूपस्यापि अंशस्य व्यंजना वेद्यता न संभवति, अपितु अर्थापत्ति वेद्यता संभवति। तो अर्थापत्ति प्रमाणेन वेद्यत्वात् अत्र व्यंग्यता न नास्ति। तदेव उच्यते इति चेत् इति अनन्तरम् अधमत्वम् अपकृष्टत्वम् अस्ति, अपकर्षः अस्ति। तत् च अपकृष्टत्वं जात्या कर्मणा वा भवति। तत्र जात्यापकर्षं न उत्तमनायिका नायकस्य वक्ति। उत्तमनायिका नायकस्य जात्यापकर्षं जाति प्रयोज्यं जन्म प्रयोज्यं कुल प्रयोज्यं अपकर्षं न वक्ति न वदति इत्यादिना संदर्भेन भवतैव अर्थापत्ति विद्यतायाः स्फुटं वचनात्। अर्थापत्ति वेद्यता वर्तते रमण रूपे अंशे उपभोग रूपे अंशे इति स्वयं भवता प्रतिपादितम्। अन्यलभ्यस्य च शब्दार्थतायाः
अस्वीकृतेः अन्येन प्रमाणेन लभ्यः यः वर्तते अर्थः स शब्दार्थ न भवति तस्मिन् शब्दार्थता मने शब्द बोध्यता शब्द व्यापार बोध्यता न भवति शब्द प्रमाण बोध्यता न स्वीक्रियते न स्वीकृता यतो हि अज्ञातार्थ ज्ञापकम् एव प्रमाणम् तत्र भवति। तो उपभोग रूपः अर्थात रमण रूपः यः अंशः वर्तते व्यङ्ग्यस्य सोऽपि अंशः अर्थापत्ति रूपेण प्रमाणेन वेद्यः अस्ति। तो अर्थापत्ति प्रमाणेन अन्येन शब्द भिन्नेन अन्येन अर्थापत्ति प्रमाणेन लभ्यः वर्तते रमण रूपः अर्थः। अतः स शब्दस्य अर्थः अर्थात शब्दस्य यः शब्दे या व्यञ्जन शब्द वर्तते या शब्दस्य यः व्यापारः अस्ति तस्य शब्द व्यापारस्य अर्थः नास्ति शब्द प्रमाणम् एव न प्रवर्तते। तो यदि शब्द प्रमाणम् एव तत्र शब्दः यदि तत्र शब्दः प्रमाणं नास्ति न प्रवर्तते तर्हि व्यापारः एव नास्ति तत्र अविधा लक्षणा व्यञ्जना तु शब्द व्यापाराः सन्ति। इत्थं व्यञ्जकानाम् असाधारण्ये तदन्तिकमेव रन्तुं गतासि इति व्यङ्ग्य शरीरं वर्तते काव्य प्रकाशकाराभिमतं तत्र न तदन्तिक गमन रूपस्य अंशस्य व्यङ्ग्यता संभवति नापि च रमण रूपांशस्य व्यङ्ग्यता संभवति। तदन्तिक गमन रूपस्य अर्थस्य लक्षणा वेद्यता जाता लक्ष्यता जाता लक्ष्यः स जातः एवं च रमण रूपः अर्थः यः वर्तते स तु अर्थापत्ति प्रमाणेन बोध्यः जातः तर्हि तत्र व्यङ्ग्यार्थः एव न भवेत् तर्हि कथं ध्वनित्वम् ध्वनिकाव्यं तु तत्र स्वीक्रियते यत्र व्यङ्ग्यार्थः वाच्यार्थापेक्षया प्रधानं भवति। अत्र तु व्यङ्ग्यता एव नास्ति तदन्तिक गमने अथवा रमणे। और भवतापि काव्य चित्रमीमांसायां ध्वनित्वं स्वीकृतम् अस्ति ध्वनिकाव्यम् इदं वर्तते। इत्थं व्यञ्जकानाम् असाधारण्ये नाना दोषाः सन्ति।